शैलस्थलवासिने देवी पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ मङ्गलगौरी कर्तव्यं दैवमाह्निकम्। श्रीशैलस्थलवासिने देवी पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ मङ्गलगौरी कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ कामाक्षी उत्तिष्ठ हे जनयित्री। उत्तिष्ठ श्रीभ्रमराम्बा त्रैलोक्यं पावनं कुरु। श्रीगिरिजा सुवर्णगात्रे ममतानुकूले शरणं नवपादयुगले महाशक्ते। श्रीस्वामिनी मनोहर मन्दहास श्रीचक्रराजनिलयने।